कार्यक्रम के पुण्यार्चक हैं श्री आदिनाथ दिगंबर जैन, अतिशय क्षेत्र चांदखेड़ी, खानपुर, जिला झालावाड़, राजस्थान। चांदखेड़ी जो क्षेत्र है वो अतिशयों की पर्यायवाची रहा है ना। चांदखेड़ी में सदा सदा से अतिशय की चर्चा में रहा है। मूर्ति की सौम्यता तो आज तक में भारत में कोई भी, आज तक चांदखेड़ी के आदिनाथ जैसी सौम्यता कोई भी मूर्ति ला नहीं पाया। सबसे ज़्यादा सौम्य मूर्ति और एक सादा सिंपल मूर्ति का एक रूप है और अतिशयों की पर्यायवाची, जिसका आगमन, जिसकी स्थापना ही अतिशय से हुई हो, अतिशयकारी घटना से हुई हो, तो ऐसा ये चांदखेड़ी का राजस्थान का पहले दक्षिण हिस्से का बहुत बड़ी चीज़ है और एक सारी दुनिया का एक श्रद्धा का विषय है, आस्था का विषय है। जहाँ कब कौन सा अतिशय घटित हो जाए कहा नहीं कह सकता। और कोई भी घटे, कभी भी कितने अतिशय घट चुके हैं और कितने और घटना बाकी हैं। उस क्षेत्र को तो मैंने एक बार कहा था कि पहली बार ही मेरी ज़िंदगी में कभी हुआ कि जब किसी मूर्ति के दर्शन करने गए तो मैं सब कुछ भूल गया। मात्र भगवान को देखने के साथ साथ उसको आशीर्वाद देने बैठ गया कि वो धन्य है जो इस मूर्ति को यहाँ स्थापित किया। जय हो। खास तौर से राजस्थान में क्या बहुत सारे स्थानों की अपेक्षा देखा जाए तो पहली मूर्ति है जिस पर मूल नायक के ऊपर शांति धारा होती है। विश्व की सबसे सुंदर मूर्ति, सबसे आकर्षक, बिल्कुल सिंपल मूर्ति है, लेकिन आकर्षण इतना है कि व्यक्ति पलक झपकाने का भाव नहीं होता। शांतिनाथ भगवान ने धर्म चलाया था, उसके बाद आज तक कभी धर्म बंद नहीं हुआ। ऐसे ही उन बड़े बाबा के पास से जो मंगलाचरण शुरू हुआ था, आज जो भी भारत में शांति धारा हो रही है, सबका मंगलाचरण चांदखेड़ी के आदिनाथ भगवान के सामने से हुआ। ह्रीं श्रीं क्लीं ऐं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रव द्रव नमोरते भगवते श्रीमते पवित्रलेंजनभिशांति स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं अरं बं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झ्रीं झ्रीं श्रीं श्रीं द्रां द्रां द्रीं द्रीं द्रव द्रव नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मं पापं खंड खंड जय जय दय दय पचे पचे पाचे पाचे। ओम नमो अर्यं झं झीं श्रीं हं सं छं पायासा छां छीं छूं छें छों छौ छं छः श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रों ह्रौं ह्रं ह्रा द्रां द्रीं द्रव्य द्रव्य नमोरते भगवते श्रीमते ठाठास्माकं शान्तिधारकर्ता समस्त दर्शनां श्री गण धर्मात्मा पुण्यात्मा भक्तात्मा श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। अस्माकं शांतिधारकर्ता समस्त स्नातिगण चांदखेड़ी चंदुदय के सकल निर्माणकारी अतिशीघ्र सिद्धार्थम मम सकल कार्य अतिशीघ्र सिद्धार्थम सर्वविघ्न निवारणार्थम श्रीमद् भगवत सर्वक परमेष्टि परम पवित्र नमो नमः। अस्माकं शांति भट्टारक पात्पेशादा श्रद्धम श्री बल्लायु आरोग्य ऐश्वर्य वृद्धिरस्तु स्वशिष्य परशिष्य वर्ग प्रशुदन्तु नः। ओम नीं वृषभाधय श्री वर्धमान पर्यंत चतुर्विशति दन्तु भगवन्तः सर्वज्ञ परम मंगल नाम देयं यमुत्तम सिद्धि तन्वन्तु सद्धर्म कार्यमुत्तम सिद्धि पृच्छन्तु नः। ओम नमो ऋते भगवते श्रीमत् पार्थीतंकराय श्रीमत् रत्नात्य दिव्य तेजो मोती प्रभामंडल मंडिताय द्वादश गण संहिताय चतुष्ट संहिताय शमोषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय षट्चत्वारि गुण संहिताय परमेष्टि पवित्राय सम्यक ज्ञाने स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोकमयिताय अनंत संसार चक्र मदायंत ज्ञान दर्शन वीर्य सुख स्पदाय त्रैलोक वसिकराय सद्ज्ञाने सद्ब्रह्मणे उपसर्ग नाशनाय घातिकर्म क्षयकराय अज्जराय अवहाय अस्माकं शांतिधारकर्ता समस्त शांतिगण धर्मात्मा पुण्यात्मा भक्तात्मा श्री श्री विद्यासागर विश्व के समस्त प्राणियों की। मम व्याधिं धिनन्तु मम व्याधिं जनन्तु मम व्याधिं धिनन्तु। श्री जिन अभिषेक पूजा प्रसादाय सर्व सेवका नाम सर्व दोष रोग शोक भय पीड़ा नाशनं भवतु। मम कामं चिंचन देवं दे चिंचन देवं दे चिंचन देवं दे क्रोधं पापं वैरं च चिंचन देवं दे चिंचन देवं दे सर्व शत्रु विघ्नं चिंचन देवं दे सर्व उपसर्गं चिंचन देवं सर्व दे विघ्नं चिंचन सर्व देवं दे राजभयं चिंचन सर्व सिंह अष्टपदाधिकृत दोषान् चिंचन देवं दे शत्रुकृत मारन उच्चाटन विद्वेषन मोहन वशीकरणादि दोषान् चिंचन देवं दे अस्माकं शान्तिधारकतः समजदर्शनादि गणधर्मात्मा पुण्यात्मा भक्तात्मा श्री विद्या समय चतुर्विशन। आज के शांति धारा के प्रथम साधन के रूप में श्रावक सृष्टि संजय जी, पंकज जी, अनीता जी, मनीषा जी, तन्मुख जी, तनसुख जी, रितु जी, तन्मय जी, सहजल जी, प्रिया जी, गदिया परिवार, समस्त परिवार, अनिल जी, संगीता जी, हितेश जी, इशिता जी, बड़जात्या परिवार, प्रकाश जी, प्रतिभा जी, प्रतीक जी, प्रियंक जी, गोधा परिवार, अजीत कुमार जी, अपला जी, हार्दिक जी, गदिया परिवार, कनिका, प्रणब जी, लोहाड़िया परिवार, समस्त परिवार, भीलवाड़ा निवासी समस्त परिवार से श्री प्रशांत जी, दीपक जी, पंकज जी, विवेक जी, पवन जी, अरविंद जी, हम 5 ग्रुप परिवार, इटारसी निवासी समस्त परिवार से श्री पराग जी, सुनील जी, दीपाली जी, पराग जी, अनुराग जी, रूपल जी, मिताली जी, आदिश जी, मोक्षा जी, लोहाड़िया परिवार, इंदौर निवासी समस्त परिवार से 1 वर्ष की शांति धारा करने वाले श्रावक श्री बच्चू सिंह जी, श्रीमती गीता जी, अनिल जी, श्रीमती अनुज, समस्त परिवार स्वास्थ्य वार्तम अर्पण पायल अर्पित अर्चना नित्यम वीर एवं वाणी सबकी मंगल कामना हेतु राखी वाला परिवार, अलवर राजस्थान, सुख शांति समृद्धि आरोग्यार्थम श्रीमती संतरा देव जी, ब्रह्मचारी आशा दीदी जी, विमल जी, जितेंद्र जी, जतिन जी, रानी जी, रेखा जी, समस्त गोयल परिवार, सानंद संपन्नकार सुख शांति समृद्धि आरोग्यार्थम कोटा समस्त परिवार से स्वर्गीय महेंद्र कुमार जी, धर्मपत्नी मुन्ना देवी जी, पुत्र भारत जी, कुसुम जी, निर्माण जी, अरहम जी, कुसुम जी, सुख स्वास्थ्य लाभार्थम समस्त परिवार से राजेश जी, आवाजी, आरुषि, आयुष परिवार, सागर सभी कार्यों में सफलता श्रीमती उर्मिला जी, महेंद्र जी, रुमिता जी, रोशन जी, सरपुट कोट सफलता काउंसिल परिवार, गुना निवासी समस्त परिवार से नेहा जी, नेहा जी गर्भ से सुरक्षार्थम स्वास्थ्य लाभार्थम, वृतिका जी गर्भ से सुरक्षार्थम स्वास्थ्य लाभार्थम आज के असीमकालीन भक्तामर विधानकर्ता श्रावक सिटी नरेश जी, वैद साहब, निशा जी, अतिवीर जी, आर्यस्त समस्त वैद परिवार, वल्लभवाड़ी कोटा निवासी समस्त परिवार से नमिता जी, शैलेश जी, अक्षत, आशी, सिद्धार्थ जी, नई दिल्ली निवासी समस्त परिवार से अखिलेश जी, किरण जी, समस्त परिवार विजयनगर इंदौर निवासी समस्त परिवार से देखने वाले सुनने वाले समस्त श्रावक चक्रम विक्रम सत्य बल सौर्य शांति पूरे पूरे सर्व जीवनन्ना कुरु कुरु सर्व अभ्यानन्ना कुरु कुरु सर्व गोकुलानन्ना कुरु कुरु सर्व राजानन्ना कुरु कुरु सर्व ग्राम नगर खेड़कर बट बंदर मुसलम मायना कुरु कुरु सर्वानन्ना कुरु कुरु स्वाहा। यत्सुखं त्रिलोकेषु व्याधि विषन् विवर्तम् अव्यं क्षेमं आरोगं स्वस्तिरस्तु प्रेते श्री शांतिरस्तु श्रीमस्तु जयवस्तु तथास्तु जय दीर्घस्तु तथास्तु आरोग्यस्तु तथास्तु पुष्टिरस्तु तथास्तु समृद्धिरस्तु तथास्तु कल्याणमस्तु तथास्तु सुखमस्तु तथास्तु अभिवृद्धिरस्तु तथास्तु आशीष दीर्घायुरस्तु तथास्तु गोलको धनादि सदसन्तु तथास्तु सद्धं श्रीबल आयु आरोग्य वृद्धिरस्तु तथास्तु। ओम ह्रीं श्रीं क्लीं ऐं नमः शिवशयनाथ पितरनमोदेन्ताणं हों सर्वे शान्तिं कुरु कुरु। आयुबलविलासं सकल सुखं फलं दान्तं नल्पं धीरं वीरं गरीरं निरूपं मनो ततोत्कीर्तिं सिद्धिं वृद्धिं समृद्धिं प्रतिं तत्युच्चैः पितापं कान्तिं शान्तिं समाधिं वेत्ता जगत्तत्तं शान्तिधारा वेत्ता जगत्तत्तं शान्तिधारा वेत्ता जगत्तत्तं शान्तिधारा। सम्पूजकानां प्रतिपालकानां यतीन्द्र सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शान्तिं भगवान् जिनेन्द्र। ॐ ह्रीं श्री आदिनाथ भुवनकष्टप्रातर्मध्ये छत्रत्रय स्थापनम। ओम ह्रीं श्री आदिनाथ भुवनकष्टप्रातर्मध्ये चमरध्वज स्थापनम करोमि। ओम ह्रीं श्री आदिनाथ भुवनकष्टप्रातर्मध्ये छत्र चमर भामंडल अष्टप्रातर आदि स्थापनम करोमि। इस कार्यक्रम के पुण्यार्चक थे श्री आदिनाथ दिगंबर जैन, अतिशय क्षेत्र चांदखेड़ी, खानपुर, जिला झालावाड़, राजस्थान।